नारायण्यं चैप्टर् 18। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यथितमति स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यं न्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशा मनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्काघे परिमथिता तथोदुरण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातपृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभावि भूरिवीर्यः वेनार्त्या कबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा समाम् अकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीनभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूम् अदूदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन् आरब्धे शततम् अवाजिमेधयागे स्पर्धालुशतमख एत्यनीचवेषो हृत्याश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे कृतो समाप्तौ साक्षात् त्वं मधुरिपुम् ऐक्षता स्वयं स्वं तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपद कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् नारायण अखिलगुरो भगवन् नमस्ते।